जय जगन्नाथ। अथ पंचदश अध्याय पुरुषोत्तम योग। ऊर्ध्वमूलमधःशाखामश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबलाः। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्योः तथोपलभ्यते नान्तो न चार्दि न च सम्प्रतिष्ठा। अश्वत्थमेनं सविरूढमूलम् मसङ्गशस्त्रेण दृढेन छित्त्वा। ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्यो यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृतकामाः। द्वन्द्वैः विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदम् अव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते उधाम परमं मम। ममैवांशो जीवलोके जीवभूतः सनातनः। मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदाप्नोति यच्चाप्युत कामश्चितीश्वरः गृहीत्वेतानि सञ्जाति वायुर्गन्धानि वासयात्। स्तोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्युतं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्तात्मन्यव्यवस्थितं यतन्तोऽपि कृतात्मानो नैनं पश्यन्त चेतसः। यदादित्यगतं तेजो जगद्भासयत्यखिलं यच्चन्द्रियमसि यच्चाग्नौ ततेजो विद्धि मामकम्। गामाविश्य च भूतानि धारयाम्यहं ओजसा उष्मामि चौषधीः सर्वाः समभूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं। सर्वस्य चाहं हृदि सन्निविष्टो मतः स्मृतिज्ञानं पोहनं च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत् वेद चाहम्। द्वाविमो पुरुषो लोके क्षरश्चाक्षर एव च। क्षरः सर्वाणि भूतानि कूटस्थक्षर उच्यते। उत्तमः पुरुषस्तन्यः परमात्मेतु द्राह्युतः यो लोकत्रयमाविश्य बिभर्त्यईश्वरः। यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतस्मिन् लोके वेदे च प्रथितः पुरुषोत्तमः। यो मेमेव स मूढो जानाति पुरुषोत्तमं सर्वविभजति मां सर्वभावेन भारत। इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ। एतत् बुद्ध्या बुद्धिमान् स्यात् कृतकृत्यश्च भारत।